एकादश सर्गः। भूय एव हि राजेन्द्र शृणु मे वचनं हितं यथा स देवप्रवरः कथयामास बुद्धिमान्। अङ्गराजेन सख्यं च तस्य राज्ञः भविष्यति। कन्या च अस्य महाभागा शान्ता नाम भविष्यति। पुत्रस्तु अङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः। तं स राजा दशरथः गमिष्यति महायशाः। अनपत्यो अस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् अहो आहरेत त्वया आज्ञप्तः सन्तान अर्थं कुलस्य च। श्रुत्वा राज्ञः अथ तद्वाक्यं मनसा च विचिन्त्य च प्रदास्यते पुत्रवन्तं शान्ता भर्तारम् आत्मवान्। प्रतिगृह्य च तं विप्रं स राजा विगतज्वरः आहरिष्यति तं यज्ञं प्रहृष्टेन अन्तरात्मना। तं च राजा दशरथः यशस्कामः कृताञ्जलिः ऋष्यशृङ्गं द्विजश्रेष्ठं वरिष्यति धर्मवित्। यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः लभते च स तं कामं द्विजमुख्यात् विशाम्पतिः। पुत्राश्च अस्य भविष्यन्ति चत्वारः अमितविक्रमाः वंशप्रतिष्ठानकराः सर्वभूतेषु विश्रुताः। एवं स देवप्रवरः पूर्वं कथितवान् कथां। सनत्कुमारः भगवान् पुरा देवयुगे प्रभुः स त्वं पुरुष शार्दूल समानय सुसत्कृतं। स्वयमेव महाराज गत्वा स बलवाहनः सुमन्त्रस्य वचः श्रुत्वा हृष्टः दशरथः अभवत्। अनुमान्य वसिष्ठं च सूतवाक्यं निशाम्य च स अन्तःपुर सह अमात्यः प्राययौ यत्र स द्विजः। वनानि सरितश्चैव व्यतिक्रम्य शनैः अभिचक्राम तं देशं यत्र वै मुनिपुङ्गवः आसाद्य तं द्विजश्रेष्ठं रोमपाद समीपगं ऋषिपुत्रं ददर्श अत दीप्यमानम् इव अनलं। ततो राजा यथायोग्यं पूजां चक्रे विशेषतः सखित्वा तस्य वैराग्यः प्रकृष्टेन अन्तरात्मना। रोमपादेन च आख्यातं ऋषिपुत्राय धीमते सख्यं सम्बन्धकं चैव तदा तं प्रत्यपूजयत्। एवं सुसत्कृतस्तेन सह उषित्वा नरर्षभः 7-8 दिवसान् राजा राजानमिदमब्रवीत्। शान्ता तव सुता राजन् सहभर्त्रा विशाम्पते मदीयं नगरं यातो कार्यं हि महत् उद्यतं। तथा इति राजा संश्रुत्य गमनं तस्य धीमतः उवाच वचनं विप्रं गच्छ त्वं सह भार्यया। ऋषिपुत्रः प्रतिश्रुत्य तथा इति आह नृपं। तदा स नृपेण अभ्यनुज्ञातः प्राययौ सह भार्यया। तौ अन्योन्य अञ्जलिं कृत्वा स्नेहात् संश्लिष्य च उरसा ननन्दतुः दशरथः रोमपादश्च वीर्यवान्। ततः सुहृदम् आपृच्छ्य प्रस्थितः रघुनन्दनः पौरेषु प्रेषयामास दूतान् वै शीघ्रगामिनः। क्रियतां नगरं सर्वं क्षिप्रमेव सुअलङ्कृतं दूपितं सिक्तसंपृष्टं पथकाभिः अलङ्कृतं। ततः प्रकृष्टाः पौराः ते श्रुत्वा राजानमागतं तथा चक्रुश्च तत्सर्वं राज्ञा यत् प्रेषितं तदा। ततः सुअलङ्कृतं राजा नगरं प्राविवेशः शङ्खदुन्दुभिः निर्ह्लादैः पुरस्कृत्वा द्विजऋषभं। ततः प्रमुदिताः सर्वे दृष्ट्वा वै नागराद्विजं प्रवेश्यमानं सत्कृत्य नरेन्द्रेण इन्द्रकर्मणा यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् अन्तःपुरं प्रवेश्य येनं पूजां कृत्वा च शास्त्रतः कृतकृत्यं तदा आत्मानं मेने तस्य उपवाहनात्। अन्तःपुराणि सर्वाणि शान्तां दृष्ट्वा तथा आगतां सह भर्त्रा विशालाक्षीं प्रीत्या आनन्दम् उपागमन्। पूज्यमाना तु ताभिः सा राज्ञा चैव विशेषतः उवास तत्र सुखिता कञ्चित् कालं सह द्विजा। इत्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 11 सर्गः। सीतारामाभ्यां नमः। 12 सर्गः। ततः काले बहुतिते कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञः यष्टुं मनो अभवत्। ततः प्रणम्य शिरसा तं विप्रं देववर्णिनं यज्ञाय वरयामास सन्तानार्थं कुलस्य च। तथा इति च सह राजानम् उवाच वसुधाधिपं सम्भाराः सम्प्रियन्तां ते तुरगश्च विमुच्यतां सरैवाच उत्तरे तीरे यज्ञभूमिः विधीयतां। ततो अब्रवीत् नृपः वाक्यं ब्राह्मणान् वेदपारगान् सुमन्त्र आवाहय क्षिप्रं ऋत्विजो ब्रह्मवादिनः सुयज्ञं वामदेवं च जाबालिं मत काश्यपं
पुरोहितं वसिष्ठं च ये च अन्ये द्विजसत्तमाः ततः सुमन्त्रः त्वरितं गत्वा त्वरितविक्रमः समानयत् स तान् सर्वान् समस्तान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथः तदा धर्मार्थसहितं युक्तं श्लक्ष्णं वचनमब्रवीत् मम तातप्यमानस्य पुत्रार्थं नास्ति वै सुखं पुत्रार्थं हयमेदेन यच्छामि इति मतिर्मम तदहं यष्टुमिच्छामि हयमेदेन कर्मणा ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि च अपि चापि अहं ततः साधु इति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतं ऋष्यशृङ्गपुरोगाश्च प्रत्यूचुः नृपतिं तदा संभाराः सम्प्रियन्तां ते दुरगश्च विमुच्यतां सरयुवाश्च उत्तरे तीरे यज्ञभूमिः विधीयतां सर्वथा प्राप्स्यसे पुत्रान् शतुरः अमितविक्रमान् यस्य ते धार्मिके बुद्धिः इयं पुत्रार्थम् आगता ततः प्रीतो अभवत् राजा श्रुत्वा तु द्विजभाषितम् अमात्यान् अब्रवीत् राजा हर्षेण इदं शुभाक्षरं गुरूणां वचनात् शीघ्रं संभाराः सम्प्रियन्तु मे समर्थ अधिष्ठतश्च अश्वः स उपाध्यायः विमुच्यतां सरयुवाश्च उत्तरे तीरे यज्ञभूमिः विधीयतां शान्तयः च अभिवर्धन्तां यथा कल्पं यथा विधि शक्यः कर्तुम् अयं यज्ञः सर्वेण अपि महीक्षिता न अपराधो भवेत् कष्टः यदि अस्मिन् क्रतुसप्तमे छिद्रं हि मृगयन्ति एते विद्वांसः ब्रह्मराक्षसाः विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुरेष समाप्यते तदा विधानं क्रियतां समर्थाः करणेषु इह तथा इति च ततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यं यदा आज्ञप्तुम् अकुर्वथ ततो द्विजाः ते धर्मज्ञम् अस्तुवन् पार्थिवर्षभम् अज्ञाताः ततः सर्वे पुनर्जग्मुः यथागतं गतेषु तेषु विप्रेषु मन्त्रिणः तान् नराधिपः विसर्जयित्वा सोम्भेष्म प्रविवेश महामतिः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 12 सर्गः सीतारामाभ्यां नमः। 13 सर्गः पुनः प्राप्ते वसन्ते तु पूर्णसंवत्सरो अभवत् प्रसवार्थं गतो यष्टुं हयमेदेन वीर्यवान् अभिवाद्य वसिष्ठं च न्यायतः प्रतिपूज्य च अब्रवीत् प्रश्रितं वाक्यं प्रसवार्थं द्विजोत्तमं यज्ञः मे क्रियतां ब्रह्मन् यथा उक्तं मुनिपुङ्गव यथा न विघ्नाः क्रियन्ते यज्ञ अङ्गेषु विधीयतां भवान् स्निग्धः सुहृत् मह्यं गुरुश्च परमो महान् ओडव्यः भवता चैव भारः यज्ञस्य च उद्यतः तथा इति च स राजानम् अब्रवीत् द्विजसत्तमः करिष्ये सर्वमेतद् भवता यत् समर्थितं ततो अब्रवीत् द्विजान् वृद्धान् यज्ञकर्मसु निष्ठितान् स्थापत्ये निष्ठितांश्चैव वृद्धान् परमधार्मिकान् कर्मान्तिकान् शिल्पकारान् वर्धकीन् कनकान् अपि गणिकान् शिल्पिनश्चैव तथा एव नटनर्तकान् तथा शुचि शास्त्रविदः पुरुषान् बहुश्रुतान् यज्ञकर्म समीहन्तां भवन्तः राजशासनात् इष्टका बहुसाहस्री शीघ्रम् आनीयतामिति उपकार्याः क्रियन्तां च राज्ञः बहुगुणान्विताः ब्राह्मण आवसताश्चैव कर्तव्याः शतशः शुभाः भक्ष्य अन्नपानैः बहुभिः समुपेताः सुनिष्ठिताः तथा पौरजनस्यापि कर्तव्याश्च सुविस्तराः आगतानां सुदूराच्च पार्थिवानां पृथक् पृथक् वाजिवारणशालाश्च तथा शय्यागृहाणि च भटानां महद् आवासाः वैदेशिक निवासिनाम् आवासाः बहुभक्ष्याः वै सर्वकामैः उपस्थिताः तथा पौरजनस्यापि जनस्य बहुशोभनं दातव्यम् अन्नं विधिवत् सत्कृत्य न तु लीलया सर्ववर्णा यथा पूजां प्राप्नुवन्ति सुसत्कृताः न च अवज्ञा प्रयोक्तव्या कामक्रोधवशादपि यज्ञकर्मसु ये व्यग्राः पुरुषाः शिल्पिनस्तथा तेषामपि विशेषेण पूजाकार्या यथाक्रमं ये स्युः सम्पूजिताः सर्वे वसुभिः भोजनेन च यथा सर्वं सुविहितं न किञ्चित् परिहीयते तथा भवन्तः कुर्वन्तो प्रीतियुक्तेन चेतसा ततः सर्वे समागम्य वसिष्ठम् इदमब्रुवन् यथेष्टं तत् सुविहितं न किञ्चित् परिहीयते यथोक्तं तत् करिष्यामः न किञ्चित् परिहास्यते
ततः सुमन्त्रमाहूय वसिष्ठः वाक्यमब्रवीत् निमन्त्रयस्व नृपतीन् पृथिव्यां ये च धार्मिकाः ब्राह्मणान् क्षत्रियान् वैश्यान् शूद्रान् शैव सहस्रशः समानयस्व सत्कृत्य सर्वदेशेषु मानवान् मिथिलाधिपतिं शूरं जनकं सत्यवादिनं तम् आनीय महाभागं स्वयमेव सुसत्कृतं पूर्वं सम्बन्धिनं ज्ञात्वा ततः पूर्वं रमीमिते तथा काशीपतिं स्निग्धं सततं प्रियवादिनं सद्वृत्तं देवसङ्काशं स्वयमेव आनयस्वः तथा केकयराजानं वृद्धं परमधार्मिकं श्वशुरं राजसिंहस्य सपुत्रं तम् इह आनय अङ्गेश्वरं महेश्वासं रोमपादं सुसत्कृतं वयस्यं राजसिंहस्य सपुत्रं तमिह आनय तथा कोसलराजानं भानुमन्तं सुसत्कृतं मागध अधिपतिं शूरं सर्वशास्त्रविशारदं प्राप्तिज्ञं परम उदारं सत्कृतं पुरुषऋषभं राज्ञः शासनम् आदाय चोदयस्व नृपऋषभान् प्राचीनान् सिन्धुसौवीरान् सौराष्ट्रेयांश्च पार्थिवान् दक्षिणात्यान् नरेन्द्राश्च समस्तान् आनयस्वः सन्ति स्निग्धाश्च ये च अन्ये राजानः पृथ्वीतले तान् आनय यथा क्षिप्रं सा अनुगान् सह बान्धवान् एतान् दूतैः महाभागैः आनयस्व नृप आज्ञया वशिष्ठवाक्यं तच्छ्रुत्वा सुमन्त्रः त्वरितं तदा व्यादिशत् पुरुषान् तत्र राज्ञम् आनयने शुभान् स्वयमेव हि धर्मात्मा प्रयातः मुनिशासनात् सुमन्त्रः त्वरितः भूत्वा समानेतुं महामतिः ते च कर्मान्तिकाः सर्वे वसिष्ठाय महर्षये सर्वं निवेदयन्ति स्म यज्ञे यद् उपकल्पितं ततः प्रीतः द्विजश्रेष्ठः तान् सर्वान् मुनिः अब्रवीत् अवज्ञया न दातव्यं कस्यचित् लीलयापि वा अवज्ञया कृतं हन्यात् दातारं नात्र संशयः तथा कैश्चिद् अहोरात्रैः उपयाता महीक्षितः बहूनि रत्नानि आदाय राज्ञः दशरथस्य ततो वसिष्ठः सुप्रीतः राजानम् इदमब्रवीत् उपयाता नरव्याघ्र राजानः तव शासनात् मयापि सत्कृताः सर्वे यथार्हं राजसत्तम यज्ञियं च कृतं सर्वं पुरुषैः सुसमाहितैः निर्यातु च भवान् यश्चुं यज्ञ आयतनम् अन्तिकात् सर्वकामैः उपकृतैः उपेतं वै समन्ततः द्रष्टुमर्हसि राजेन्द्र मनसा एव विनिर्मितं तथा वसिष्ठवचनात् ऋष्यशृङ्गस्य च उभयोः दिवसे शुभनक्षत्रे निर्यातः जगतीपतिः ततो वसिष्ठप्रमुखाः सर्व एव द्विजोत्तमाः ऋष्यशृङ्गं पुरस्कृत्य यज्ञकर्म आरम्भन् तथा यज्ञवाटं गता सर्वे यथा शास्त्रं यथा विधि श्रीमांश सह पत्नीभिः राजा दीक्षाम् उपाविशत् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 13 सर्गः सीतारामाभ्यां नमः 14 सर्गः अथ संवत्सरे पूर्णे तस्मिन् प्राप्ते तुरङ्गमे सरैवाश्च उत्तरे तीरे राज्ञः यज्ञो अभ्यवर्तत ऋष्यशृङ्गं पुरस्कृत्य कर्म चक्रुः द्विजर्षभाः अश्वमेधे महायज्ञे राज्ञो अस्य सुमहात्मनः कर्म कुर्वन्ति विधिवत् याजका वेदपारगाः यथा विधि यथा न्यायं परिक्रामन्ति शास्त्रतः प्रवर्ग्यं शास्त्रतः कृत्वा तथा एव उपसदं द्विजाः चक्रुश्च विधिवत् सर्वम् अधिकं कर्मशास्त्रतः अभिपूज्य तदा हृष्टाः सर्वे चक्रुः यथा विधिः प्राप्तः सवनपूर्वाणि कर्माणि मुनिपुङ्गवाः ऐन्द्रश्च विधिवत् तद्दत्तः राजा च अभिषुतः अनगः मध्यं दिनं च सवनं प्रावर्तत यथाक्रमं तृतीयसवनं चैव राज्ञो अस्य सुमहात्मनः चक्रुस्ते शास्त्रतः दृष्ट्वा यथा ब्राह्मणपुङ्गवाः आह्वयान् चक्रिरे तत्र शक्रादीन् विविधोत्तमान् ऋष्यशृङ्गादयो मन्त्रैः शिक्षा अक्षरसमन्वितैः गीतिभिः मधुरैः स्निग्धैः मन्त्र आह्वानैः यथा अर्हतः होतारः ददुः आवाह्य कविभागान् दिवौकसां च आहूतमभूत् तत्र स्खलितं वा न च किञ्चन दृश्यते ब्रह्मवत्सर्वं क्षेमयुक्तं हि चक्रिरे न तेषु अहस्सु श्रान्तः वा क्षुदितः वा न दृश्यते न अविद्वान् ब्राह्मणः कश्चित् न अशथ अनुचरः तथा ब्रह्मणा भुञ्जते नित्यं
नाथवन्तश्च भुञ्जते तापसा भुञ्जते चापि श्रमणाश्चैव भुञ्जते वृद्धाश्च व्याधिताश्चैव स्त्रीबालाश्च तथैव च अनिशं भुञ्जमानानां न तृप्तिः उपलभ्यते धीयतामन्नं वासांसि विविधानि च इति संचोदिताः तत्र तथा चक्रुः अनेकशः अन्नकूटाश्च दृश्यन्ते बहवः पर्वतोपमाः दिवसे दिवसे तत्र सिद्धस्य विधिवत्तदा नानादेशात् अनुप्राप्ताः पुरुषाः स्त्रीगणाः तथा अन्नपानैः सुविहिताः तस्मिन् यज्ञे महात्मनः अन्नं हि विधिवत् स्वादु प्रशंसन्ति द्विजर्षभाः अहो तृप्ताः स्म भद्रं ते इति शुश्राव राघवः सुअलङ्कृताश्च पुरुषाः ब्राह्मणान् पर्यवेशयन् उपासन्ते च तान् अन्ये सुमृष्टिमणिकुण्डलाः कर्मान्तरे तदा विप्राः हेतुवादान् बहूनपि प्राहुः सुवाग्मिनः धीराः परस्परजिगीषया दिवसे दिवसे तत्र संस्तरे कुशला द्विजाः सर्वधर्माणि चक्रुः ते यथा शास्त्रं प्रचोदिताः न अषडङ्गवित् आसीत् न अव्रतः न अबहुश्रुतः सदस्याः तस्य वैराग्यः न अवादकुशलः द्विजः प्राप्ते यूप उच्छ्रये तस्मिन् षड्बैल्वाः कादिराः तदा तावन्तः बिल्वसहिताः पर्णिनश्च तथा परे श्लेष्मातः मयः दिष्टः देवदारुमयस्तदा दौयेव तत्र विहितौ बाहुव्यस्तपरिग्रहौ कारिताः सर्वे एव एते शास्त्रज्ञैः यज्ञकोविदैः शोभार्थं तस्य यज्ञस्य काञ्चन अलङ्कृता अभवन् 21 यूपाः ते 21 अरत्नयः वासोभिः 21 एकैकं सम् अलङ्कृताः विन्यस्ता विधिवत् सर्वे शिल्पिभिः सुकृता दृढाः अस्त्रयः सर्व एव श्लक्ष्णरूपसमन्विताः आच्छादिताः ते वासोभिः पुष्पैः गन्धैश्च पूजिताः सप्त ऋषयः दीप्तिमन्तः विराजन्ते यथा दिवि इष्टकाश्च यथा न्यायं कारिताश्च प्रमाणतः चित अग्निः ब्राह्मणैः तत्र कुशलैः शिल्पकर्मणि स चित्यः राजसिंहस्य संचितः कुशलैः द्विजैः गरुडः रूपपक्षो वै त्रिगुण अष्टादशात्मकः नियुक्ताः तत्र पशवः तद् उद्दिश्य दैवतम् उरगाः पक्षिणश्चैव यथा शास्त्रं प्रचोदिताः शामित्रे तु हयः तत्र तथा जलचराश्च ये ऋषिभिः सर्वमेव एतत् नियुक्तं शास्त्रतः तदा पशूनां 300 तत्र यूपेषु नियतं तदा अश्वरत्नतमं तत्र राज्ञः दशरथस्य कौसल्या तं हयं तत्र परिचर्य समन्ततः कृपाणैः विससारेण त्रिभिः परमया मुदा पतत्रिना तदा सार्धं सुस्थितेन च ते चेतसा अवसद्रजनीमेकां कौसल्या धर्मकाम्यया होता अध्वर्युः तथा उद्गाता हस्तेन समयोजयन् महिष्या परिवृत्या अथ वावाथाम् अपरां तथा पतत्रिणः तस्य वपाम् उद्धृत्य नियत इन्द्रियः ऋत्विक् परमसम्पन्नः श्रपयामास शास्त्रतः धूमगन्धं वपायाः तु जिघ्रति स्म नराधिपः यथा कालं यथा न्यायं निर्नुदन् पापमात्मनः हयस्य यानि च अङ्गानि तानि सर्वाणि ब्राह्मणाः अग्नौ प्रास्यन्ति विधिवत् समस्ताः षोडश ऋत्विजः प्लक्षशाखासु यज्ञानाम् अन्येषां क्रियते हविः अश्वमेधसे यज्ञस्य वैतसः भागयिष्यते त्रयोः अश्वमेधः संख्यातः कल्पसूत्रेण ब्राह्मणैः चतुष्टोममहः तस्य प्रथमं परिकल्पितम् उक्तं द्वितीयं संख्यातम् अतिरात्रं तथा उत्तरं कारिताः तत्र बहवः विहिताः शास्त्रदर्शनात् ज्योतिष्ठोम आयुषी चैवं
अतिरात्रौ च निर्मितौ अभिजित् विश्वजित् चैवम् आप्तोर्यामो महाक्रतुः प्राचीं होत्रे ददौ राजा दिशं स्वकुलवर्धनः अद्वर्यवे प्रतीचीन्तु ब्रह्मणे दक्षिणां दिशम् उद्गात्रे तु तथा उदीचीं दक्षिणैषा विनिर्मिता अश्वमेधे महायज्ञे स्वयंभू विहिते पुरा क्रतुं समाप्यतु तदा न्यायतः पुरुषर्षभः ऋग्विद्भ्यः हि ददौ राजा धरां तां कुलवर्धनः एवं दत्त्वा प्रकृष्टः अभूत् श्रीमान् इक्ष्वाकुनन्दनः ऋद्विजः तु अब्रुवन् सर्वे राजानं गदकिल्बिषम् भवानेव महीं कृष्णाम् एकः रक्षितुमर्हति न भूम्या कार्यम् अस्माकं न हि शक्ता स्म पालने रताः स्वाध्यायकरणे वयं नित्यं हि भूमिप निष्क्रियं किञ्चित् एव इह प्रयच्छतु भवानिति मणिरत्नं सुवर्णं वा गावः यद्वा समुद्यतं तत्प्रयच्छ नृपश्रेष्ठ धरण्या न प्रयोजनम् एवमुक्तः नरपतिः ब्राह्मणैः वेदपारगैः गवां शतसहस्राणि दश तेभ्य ददौ नृपः दशकोटिं सुवर्णस्य रजतस्य चतुर्गुणं ऋत्विजस्तु ततः सर्वे प्रददुः सहिता वसुः ऋष्यशृङ्गाय मुनये वसिष्ठाय च धीमते ततस्ते न्यायतः कृत्वा प्रविभागं द्विजोत्तमाः सुप्रीतमनसः सर्वे प्रत्युचुः मुदिता वृषं ततः प्रसर्पकेभ्यस्तु हिरण्यं सुसमाहितः जाम्बूनदं कोटिसंख्यं ब्राह्मणेभ्यो ददौ तदा दरिद्राय दुजाय अथ हस्ताभरणमुत्तमं कस्मैश्चित् याचमानाय ददौ राघवनन्दनः ततः प्रीतेषु विधिवत् द्विजेषु द्विजवत्सलः प्रणाममकरो तेषां हर्षव्याकुलित इन्द्रियः तस्य आशिषोऽथ विविधा ब्राह्मणैः समुदाहृताः उदारस्य नृवीरस्य धरण्यां पतितस्य च ततः प्रीतमना राजा प्राप्य यज्ञम् अनुत्तमं पाप अपहं स्वः नयनं दुस्तरं पार्थिवर्षभैः ततो अब्रवीदृश्यशृङ्गं राजा दशरथः तदा कुलस्य वर्धनं तत्तु कर्तुमर्हसि सुव्रत तथा इति च स राजानम् उवाच द्विजसत्तमः भविष्यन्ति सुता राजन् चत्वारः ते कुलोद्वहाः स तस्य वाक्यं मधुरं निशम्य प्रणम्य तस्मै प्रयतो नृपेन्द्रः जगामहर्षं परमं महात्मा तं ऋष्यशृङ्गं पुनरपि उवाच इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 14 सर्गः सीतारामाभ्यां नमः 15 सर्गः मेधावीति तदोद्यात्वा स किञ्चित् इदम् उत्तरं लब्धसज्ञः ततः तं तु वेदज्ञः नृपम् अब्रवीत् इष्टिं ते अहं करिष्यामि पुत्र्यां पुत्रकारणात् अथर्वशिरसि प्रोक्तैः मन्त्रैः सिद्धां विधानतः ततः प्राक्रमत् इष्टिं तां पुत्र्यां पुत्रकारणात् जुहौ अग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थं वै समवेता यथाविधि ताः समेते यथा न्यायं तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारं ब्रह्माणं वचनं ततः भगवन् त्वत्प्रसादेन रावणः नाम राक्षसः सर्वान् बाधते वीर्यात् शासितुं तं न शक्नुमः त्वया तस्मै वरो दत्तः प्रीतेन भगवन् तदा मानयन्तश्च तं नित्यं सर्वं तस्य क्षमामहे उद्वेजयति लोकान् त्रीन् उश्रितान् द्वेष्टि दुर्मतिः शक्रं 13 राजानं प्रदर्शयितुम् इच्छति ऋषीन् यक्षान् स गन्धर्वान् ब्राह्मणान् असुरान् तदा अतिक्रामति दुर्दर्शः वरदानेन मोहितः न एनं सूर्यः प्रतपति पार्श्वे वाति न मार्तः चलोर्मिवाली तं दृष्ट्वा समुद्रे अपि न कम्पते तन्महत् नख भयं तस्मात् राक्षसात् घोरदर्शनात् वदार्थं तस्य भगवन् उपायं कर्तुमर्हसि एवमुक्तः सुरैः सर्वैः चिन्तयित्वा ततो अब्रवीत् हन्त अयं विदितः तस्य वधोपायः दुरात्मनः तेन गन्धर्वयक्षाणां देवतानां च राक्षसाम् अवध्यः अस्मि इति वाक् उक्ता तथा इत्युक्तं च तन्मया न अकीर्तयत् अवज्ञानात् तद् रक्षः मानुषान् तदा तस्मात् स मानुषाद् वध्यः
मृत्युः न अन्यः अस्य विद्यते। एतत् श्रुत्वा प्रियं वाक्यं ब्रह्मणा सम् उदाहृतं। देवाः महर्षयः सर्वे प्रकृष्टाः ते अभवन् तदा। एतस्मिन् अन्तरे विष्णुः उपायतः महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः वैनतेयं समारुह्य भास्करः तोयदं यथा तप्तघाटककेयूरः वन्द्यमानः सुरोत्तमैः ब्रह्मणा च समागत्य तत्र तस्थो समाहितः तम् अब्रुवन् सुराः सर्वे सम् अभिष्टूय सन्नताः त्वां नियोक्ष्यामहे विष्णो लोकानां हितकाम्यया। राज्ञः दशरथस्य त्वम् अयोध्याधिपतेः विभो धर्मज्ञस्य वदान्यस्य महर्षि समतेजसः अस्य भार्यास्तु तिसृषु ह्री श्री कीर्ति उपमासु च विष्णो पुत्रत्वम् आगच्छ कृत्वा आत्मानं चतुर्विधं तत्र त्वं मानुषः भूत्वा प्रवृद्धं लोककण्टकम् अवध्यं दैवतैः विष्णो समरे जहि रावणं स हि देवान् स गन्धर्वान् सिद्धांश ऋषिसप्तमान् राक्षसः रावणः मूर्खः वीर्य उद्रेकेण बाधते ऋषयश्च ततस्तेन गन्धर्व अप्सरसः तथा क्रीडन्तः नन्दनवने रौद्रेण विनिपातिताः वदार्थं वयम् आयाताः तस्य वै मुनिभिः सह सिद्धगन्धर्व यक्षाश्च ततः त्वां शरणं गताः त्वं गतिः परमादेव सर्वेषां नः परन्तप वदाय देव शत्रूणां नृणां लोके मनः कुरु एवं स्तुवतस्तु देवेशः विष्णुस्त्रिदश पुङ्गवः पितामह पुरोगमान् स्थान् सर्वलोक नमस्कृतः अब्रवीत् त्रिदशान् सर्वान् समेतान् धर्मसंहितान् भयं त्यजत भद्रं वः हितार्थं युधि रावणं स पुत्रपौत्रं स अमात्यं स मन्त्री ज्ञाति बान्धवं हत्वा क्रूरं दुरादर्शं देवर्षीणां भयावहं दशवर्षसहस्राणि दशवर्षशतानि च वत्स्यामि मानुषे लोके पालयन् पृथिवीमिमाम् एवं दत्त्वा वरं देवः देवानां विष्णुरात्मावान् मानुष्ये चिन्तयामास जन्मभूमिम् अथ आत्मनः ततः पद्मपलाशाक्षः कृत्वा आत्मानं चतुर्विधं पितरं रोचयामास तदा दशरथं नृपं ततो देवर्षिगन्धर्वाः स रुद्राः स अप्सरोगणाः स्तुतिभिः दिव्यरूपाभिः तुष्टुवुः मधुसूदनं तम् उद्धतं रावणम् उग्रतेजसं प्रवृद्धदर्पं त्रिदशेश्वरद्विषं वीरावणं साधु तपस्वी कण्टकं तपस्विनाम् उद्धर तं भयावहं तमेव हत्वा सबलं सबान्धवं वीरावणं रावणम् उग्रपौरुषं स्वर्लोकम् आगच्छ गतज्वरश्चिरं सुरेन्द्रगुप्तं गतदोषकल्मषम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 15 सर्गः। सीतारामाभ्यां नमः। 16 सर्गः। ततो नारायणः विष्णुः नियुक्तः सुरसत्तमैः जानन्नपि सुरानेवं श्लक्ष्णं वचनमब्रवीत् उपायः को वदेतस्य राक्षसाधिपतेः सुराः यम् अहं तं सम् आस्ताय निहन्यां ऋषिकण्टकम् एवमुक्ताः सुराः सर्वे प्रत्युचुः विष्णुम् अव्ययं मानुषं रूपमास्ताय रावणं जहि संयुगे सहि तेपे तपस्तीव्रं दीर्घकालम् अरिन्दमः येन तुष्टः अभवद्ब्रह्म लोककृत् लोकपूर्वजः सन्तुष्टः प्रददौ तस्मै राक्षसाय वरं प्रभुः नानाविधेभ्यः भूतेभ्यः भयं न अन्यत्र मानुषात् अवज्ञाताः पुरातेन वरदाने हि मानवाः एवं पितामहात् तस्मात् वरदानेन गर्वितः उत्सादयति लोकान् त्रीन् स्त्रियः चापि उपकर्षति तस्मात् तस्य वधो दृष्टः मानुषेभ्यः परन्तप इति एतद् वचनं श्रुत्वा सुराणां विष्णुः आत्मवान् पितरं रोचयामास तदा दशरथं नृपं स चापि अपुत्रः नृपतिः तस्मिन् काले महाद्युतिः आयजन् पुत्र्याम् इष्टिं पुत्र ईप्सुः अरिसूदनः स कृत्वा निश्चयं विष्णुः आमन्त्र्य च पितामहम् अन्तर्धानं गतो देवैः पूज्यमानः महर्षिभिः ततो वैयजमानस्य पावकात् अतुलप्रभं भ्रातुर्भूतं महद्भूतं महावीर्यं महाबलं कृष्णं रक्ताम्बरधरं रक्त आस्यं दुन्दुभिस्वनं स्निग्ध हर्यच्छ तनुज श्मश्रु प्रवरमूर्धजम्
शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गसमुत्सेदं दृप्तशार्दूलविक्रमं दिवाकरसमाकारं दीप्त अनलशिखोपमं तप्तजाम्बूनदमयीं राजतान्तपरिच्छदां दिव्यपायससम्पूर्णां पत्नीमिव प्रियां प्रगृह्य विपुलां दौर्भ्यां स्वयं मायामयीम् इव सम अवेक्ष्य अब्रवीत् वाक्यम् इदं दशरथं नृपं प्राजापत्यं नरं विद्धि महिमाभ्यागतं नृप ततः परं तदा राजा प्रत्युवाच कृताञ्जलिः भगवन् स्वागतं ते अस्तु किम् अहं करवाणि ते अतो पुनः इदं वाक्यं प्राजापत्यः नरः अब्रवीत् राजन् अर्चयता देवान् अद्य प्राप्तम् इदं त्वया इदं तु नृपशार्दूल पायसं देवनिर्मितं प्रजाकरं गृहाण त्वं धन्यम् आरोग्यवर्धनं भार्याणाम् अनुरूपाणाम् अश्नीत इति प्रयच्छ वै तासु त्वं लप्स्यसे पुत्रान् यदर्थं यजसे नृप तथा इति नृपतिः प्रीतः शिरसा प्रतिगृह्यतां पात्रीं देव अन्नसम्पूर्णां देवदत्तां हिरण्मयीम् अभिवाद्य च तद्भूतम् अद्भुतं प्रियदर्शनं मुदा परमया युक्तः चकार प्रदक्षिणं ततो दशरथः प्राप्य पायसं देवनिर्मितं बभूव परमप्रीतः प्राप्त वित्तम् इव अदनः ततस्तद् अद्भुतं प्रख्यं भूतं परमभास्वरं संवर्तयित्वा तत्कर्म तत्रैव अन्तरदीयत हर्षरश्मिभिः उद्योतं तस्य अन्तःपुरम् आबभौ शारदस्य अभिरामस्य चन्द्रस्य इव नभो अंशुभिः सो अन्तःपुरं प्रविश्य एव कौसल्याम् इदमब्रवीत् पायसं प्रति गृह्णीष्व पुत्रीयं तु इदम् आत्मनः कौसल्यायै नरपतिः पायस अर्धं ददौ तदा अर्धात् अर्धं ददौ चापि सुमित्रायै नराधिपः कैकेय्यै च अवशिष्ट अर्धं ददौ पुत्रार्थकारणात् प्रददौ च अवशिष्ट अर्धं पायसस्य अमृतोपमम् अनुचिन्त्य सुमित्रायै पुनरेव महामतिः एवं तासां ददौ राजा भार्याणां पायसं पृथक् ताश्च एवं पायसं प्राप्य नरेन्द्रस्य उत्तमश्रियः सम्मानं मेनिरे सर्वाः प्रकर्ष उदितचेतसः ततस्तुताः प्राश्य तम् उत्तमस्त्रियः महीपतेः उत्तमपायसं पृथक् हुताशन आदित्य समान तेजसः अचिरेण गर्भेण प्रतिपेदिरे तदा ततस्तु राजा प्रतिवीक्ष्यताः स्त्रियः प्ररूढगर्भाः प्रतिलब्धमानसः बभूव हृष्टः त्रिदिवे यथा हरिः सुरेन्द्र सिद्ध ऋषिगण अभिपूजितः इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे षोडश सर्गः सीतारामाभ्यां नमः। सप्तदश सर्गः पुत्रत्वं तु गदे विष्णोराज्ञः तस्य महात्मनः उवाच देवताः सर्वाः स्वयंभूः भगवान् इदं सत्यसन्धस्य वीरस्य सर्वेषां नः हित ईशिनः विष्णोः सहायान् बलिनः सृजध्वं कामरूपिणः मायाविदश्च शूरांश्च वायुवेगसमान्वज्जवे नयज्ञान् बुद्धिसम्पन्नान् विष्णुतुल्यपराक्रमान् संहार्य उपायज्ञान् दिव्यसंहनन अन्वितान् सर्व अस्त्रगुणसम्पन्नान् अमृतप्राशनान् इव अप्सरसु च मुख्यासु गन्धर्वीणां तनूषु च यक्षपन्नगकन्यासु रुक्षविद्याधरीषु च किन्नरीणां च गात्रेषु वानरीणां तनूषु च सृजध्वं हरिरूपेण पुत्रां तुल्यपराक्रमान् पूर्वमेव मया सृष्टः जाम्बवान् ऋक्षपुङ्गवः जृम्भमाणस्य सहसा मम वक्त्रात् अजायत ते तथा उक्ता भगवता तत्प्रतिश्रुत्य शासनं जनयामासुः एवं ते पुत्रान् वानररूपिणः ऋषयश्च महात्मानः सिद्धविद्याधर उरगाः चारणाश्च सुतान् वीरान् ससर्जुः वनचारिणः वानरेन्द्रं
महेन्द्र आवम् इन्द्रः वालिनम् आत्मजं सुग्रीवं जनयामास तपनः तपतांवरः बृहस्पतिः त्यजन् बृहस्पतिः तु अजनयत् तारं नाम महाकपिं सर्ववानरमुख्यानां बुद्धिमन्तम् अनुत्तमं धनदस्य सुतः श्रीमान् वानरः गन्धमादनः विश्वकर्मा तु अजनयत् नलं नाम महाकपिं पावकस्य सुतः श्रीमान् नीलो अग्निसदृशप्रभः तेजसा यशसा वीर्यात् अत्यरिच्यत वीर्यवान् रूपद्रविणसम्पन्नौ अश्विनौ रूपसम्मतौ मैन्दं च द्विविधं चैव जनयामास तुः स्वयं वरुणः जनयामास सुषेणं नाम वानरं शरभं जनयामास पर्जन्यः तु महाबलः मारुतस्य औरसः श्रीमान् हनुमान् नाम वानरः वज्रसंहननोपेतः वैनतेयसमो जवे सर्ववानरमुख्येषु बुद्धिमान् बलवान् अपि ते सृष्टा बहुसाहस्राः दशग्रीववधोद्यताः अप्रमेयबलाः वीराः विक्रान्ता कामरूपिणः ते गज अचलसङ्काशाः वपुष्मन्तः महाबलाः ऋक्षवानरगोपुच्छाः क्षिप्रमेव अभिजज्ञिरे यस्य देवस्य द्रूपं वेषो यश्च पराक्रमः अजायत समं तेन तस्य पृथक् पृथक् गोलागुलेषु च उत्पन्नाः किञ्चित् उन्नतविक्रमाः ऋक्षिषु च तथा जाता वानराः किन्नरीषु च देवा महर्षिगन्धर्वाः यशस्विनः नागाः किंपुरुषाश्चैव सिद्धविद्याधर उरगाः बहवः जनयामासुः हृष्टाः तत्र सहस्रशः चारणाश्च सुतान् वीरान् ससृजुः वनचारिणः वानरान् सुमहाकायान् सर्वान् वै वनचारिणः अप्सरस्सु च मुख्यासु तथा विद्याधरीषु च नागकन्यासु च तथा गन्धर्वीणां तनूषु च कामरूपबल उपेताः यथा कामविचारिणः सिंहशार्दूलसदृशाः दर्पेण च बलेन च शिलाप्रकरणाः सर्वे पर्वतयोधिनः नखदंष्ट्रायुधाः सर्वे सर्व अस्त्रकोविदाः विचालयेयुः शैलेन्द्रान् भेदयेयुः स्थिरान् द्रुमान् क्षोभयेयुः च वेगेन समुद्रं सरितां पतिं धारयेयुः क्षितिं पद्भ्याम् आप्लवेयुः महार्णवान् नभस्थलं विषेयुः च गृह्णीयुः अपि तोयदान् गृह्णीयुः अपि मातङ्गान् मत्तान् प्रव्रजतो वने नर्दमानांश्च नादेन पातेयुः विहङ्गमान् ईदृशानां प्रसूतानि हरीणां कामरूपिणां शतसहस्राणि यूतपानां महात्मनां ते प्रदानेषु यूतेषु हरिणां हरियूतपाः बभूवुः यूतपश्रेष्ठान् वीरांश्च अजनयन् हरीन् अन्ये ऋक्षवतः प्रस्तान् उपतस्तुः सहस्रशः अन्ये नानाविधान् शैलान् काननानपि बेजिरे सूर्यपुत्रं च सुग्रीवं शक्रपुत्रं च वालिनं भ्रातरौ उपतस्तुः ते सर्वे च हरियुतपाः नलं नीलं हनुमन्तम् अन्यांश्च हरियुतपान् ते ताक्ष्यबलसम्पन्नाः सर्वे युद्धविशारदाः विचरन्तः अर्दयन् सर्वान् सिंहव्याघ्रमहोरगान् महाबलः महाबाहुः वाली विपुलविक्रमः जुगोपभुजवीर्येण रुक्षगोपुच्छ वानरान् तैः इयं पृथ्वी शूरैः स पर्वतवर अर्णवा कीर्णा विविधसंस्थानैः नानाव्यञ्जनलक्षणैः तैः मेघवृन्द अचलकूटसन्निभैः महाबलैः वानरयूतप अधिपैः बभूव भीमशरीररूपैः
समावृता रामसहाय हेतोः। इतिहासे श्रीमद् रामायणं वाल्मीकि आदिकाव्ये बालकाण्डे सप्तदशो सर्गः। सीतारामाभ्यां नमः। अथ 18 सर्गः। निर्वृत्ते तु कृतौ तस्मिन् हयमेधे महात्मनः प्रतिगृह्य अमराः भागान् प्रति जग्मुः यथागतं। समाप्त दीक्षा नियमः पत्रीगणसमन्वितः प्रविवेश पुरीं राजा सभृत्य बलवाहनः। यथार्हं पूजिताः तेन राज्ञा च पृथिवीश्वराः मुदिताः प्राययुः देशान् प्रणम्य मुनिपुङ्गवं श्रीमतां गच्छतां तेषां स्वगृहाणि पुरात्। ततः फलानि राज्ञां शुभ्राणि प्रहृष्टानि चकाशिरे। गतेषु पृथ्वी ईशेषु राजा दशरथः पुनः प्रविवेश पुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्राययौ सार्धं ऋष्यशृङ्गः सुपूजितः अनुगम्यमानः राज्ञा च स अनुयात्रेण धीमता। एवं विसृज्य तान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितः तत्र पुत्र उत्पत्तिं विचिन्तयन्। ततो यज्ञे समाप्ते तु ऋतूनां 6 समत्ययुः। ततश्च 12 मासे चैत्रे नवमिके स्थितौ नक्षत्रे अदितिदैवत्ये स्व उच्चसंस्थेषु 5 गृहेषु कर्कटे लग्ने वाक्पतौ इन्दुना सह प्रोद्यमाने जगन्नाथं सर्वलोक नमस्कृतं कौसल्या अजनयत् रामं दिव्यलक्षणसंयुतं विष्णोः अर्धं महाभागं पुत्रम् ऐश्वाकुनन्दनं लोहिताक्षं महाबाहुं रक्तोष्ठं दुन्दुभिस्वनं कौसल्या शुशुभे तेन पुत्रेण अमिततेजसा यथा वरेण देवानाम् अदितिः वज्रपाणिना। भरतः नाम कैकेय्यां जज्ञे सत्यपराक्रमः साक्षात् विष्णोः चतुर्भागः सर्वैः समुदितः गणैः। अथ लक्ष्मणशत्रुघ्नौ सुमित्रा अजनयत्सुतौ वीरौ सर्व अस्त्रकुशलौ विष्णोः अर्धसमन्वितौ। पुष्ये जातस्तु भरतः मीनलग्ने प्रसन्नदीः सार्पे जातौ तु सौमित्री कुलीरे अभ्युदिते रवौ। राज्ञः पुत्रा महात्मानः 4 जज्ञिरे पृथक् गुणवन्तः अनुरूपाश्च रुच्या प्रोष्ठपदोपमाः। जगुः कलं च गन्धर्वाः ननृतुश्च अप्सरोगणाः देवदुन्दुभयः नेदुः पुष्पवृष्टिश्च कात् पतत्। उत्सवश्च महान् आसीत् अयोध्यायां जन आकुलः। रत्याश्च जनसम्बादाः नटनर्तकसङ्कुलाः गायनैश्च वीराविण्यः वादनैश्च तथा अपरैः विरेजुः विपुलाः तत्र सर्वरत्नसमन्विताः। प्रदेयांश ददौ राजा सूतमागधवन्दिनां ब्राह्मणेभ्यो ददौ वित्तं गोधनानि सहस्रशः। अतीत्य 11 अहं तु नाम कर्म तथा अकरोत्। ज्येष्ठं रामं महात्मानं भरतं कैकेयी सुतं सौमित्रीं लक्ष्मणम् इति शत्रुघ्नम् अपरं तथा। वसिष्ठः परमप्रीतः नामानि कुरुते तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अददत्। ब्राह्मणानां च रत्नौघम् अमलं बहु तेषां जन्म क्रियादीनि सर्वकर्माणि अकारयत्। तेषां केतुरिव ज्येष्ठः रामः रतिकरः पितुः बभूव भूयः भूतानां स्वयंभूः इव सम्मतः। सर्वे वेदविदाः शूराः सर्वे लोकहिते रताः सर्वे ज्ञान उपसम्पन्नाः सर्वे समुदिता गुणैः। तेषामपि महातेजा रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्क इव निर्मलः। गजस्कन्दे अश्वपृष्ठे च रथचर्यासु सम्मतः धनुर्वेदे च निरतः पितुः शुश्रूषणे रतः। बाल्यात् प्रभृति सुस्निग्धः लक्ष्मणः लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुः ज्येष्ठस्य नित्यशः सर्वप्रियकरः तस्य रामस्यापि शरीरतः। लक्ष्मणः लक्ष्मीसम्पन्नः बहिप्राण इव अपरः न च तेन विना निद्रां लभते पुरुषोत्तमः। मृष्टम् अन्नम् उपानीतम् अश्नाति न हि तं विना यदा हि हयमारूढः
मृगयां याति राघवः अथ येन पृष्ठतो अभ्येति स धनुः परिपालयन् भरतस्यापि शत्रुघ्नः लक्ष्मण अवरजः हि सः प्राणैः प्रियतरो नित्यं तस्य च आसीत् तथा प्रियः स चतुर्भिः महाभागैः पुत्रैः दशरथः प्रियैः बभूव परमप्रीतः देवैः इव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणैः ह्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेव एवं प्रभावाणां सर्वेषां दीप्ततेजसां पिता दशरथः कृष्णः ब्रह्मा लोकाधिपः यथा ते चापि मनुजव्याघ्राः वैदिक अध्ययने रताः पितृशुश्रूषणरताः धनुर्वेदे च निष्ठिताः अथ राजा दशरथः तेषां दारक्रियां प्रति चिन्तयामास धर्मात्मा स उपाध्यायः स बान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छत् महातेजा विश्वामित्रः महामुनिः स राज्ञः दर्शन आकाङ्क्षी द्वार अध्यक्षान् उवाचः शीघ्रम् आख्यात मा प्राप्तं कौशिकं गादिनः सुतं तच्छ्रुत्वा वचनं तस्य राज्ञः वेश्म प्रदुद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वे राजभवनं विश्वामित्रं ऋषिं तदा प्राप्तम् आवेदयामासुः नृपाय इक्ष्वाकवेस्तदा तेषां तद्वचनं श्रुत्वा सपुरोधाः समाहितः प्रत्युज्जगाम संहृष्टः ब्रह्माणम् इव वासवः स दृष्ट्वा ज्वलितं दीप्त्या तापसं संश्रितव्रतं प्रकृष्टवदनः राजा ततो अर्घ्यम् उपहारयत् स राज्ञः प्रतिगृह्य अर्घ्यं शास्त्रदृष्टेन कर्मणा कुशलं च अव्ययं चैव पर्यपृच्छत् नराधिपं पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिकः राज्ञः पर्यपृच्छत् सुधार्मिकः अपि ते सन्नताः सर्वे सामन्त रिपवः जिताः दैवं च मानुषं चैव कर्म ते साधु अनुष्ठितं वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषींश्च तान् यथा न्यायं महाभाग उवाचः ते सर्वे हृष्टमनसः तस्य राज्ञः निवेशनं विविशुः पूजिताः तेन निषेधुश्च यथा अर्हतः अथ हृष्टमना राजा विश्वामित्रं महामुनिम् उवाच परम उदारः हृष्टः तम् अभिपूजयन् यथा मृतस्य सम्प्राप्तिः यथा वर्षम् अनूदके यथा सदृशदारेषु पुत्रजन्म अप्रजस्य वै प्रनष्टस्य यथा लाभः यथा हर्षः महा उदयः तथैव आगमनं मन्ये स्वागतं ते महामुने कं च ते परमं कामं करोमि किमु हर्षितः पात्रभूतो असि मे ब्रह्मन् दिष्टया प्राप्तो असि मानद अद्य मे सफलं जन्म जीवितं च सुजीवितं यस्मात् विप्रेन्द्रम् अद्राक्षं सुप्रभाता निशा मम पूर्वं राजर्षि शब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वम् अयुप्राप्तः पूज्यः असि बहुधा यत् मया तद् अद्भुतम् अभूत् विप्र पवित्रं परमं मम शुभक्षेत्रगतश्च अहं तव सन्दर्शनात् प्रभो ब्रूहि यत्प्रार्थितं तुभ्यं कार्यम् आगमनं प्रति इच्छामि अनुगृहीतो अहं त्वदर्थं परिवृद्धये कार्यस्य न विमर्शं च गन्तुमर्हसि सुव्रत कर्ता च अहम् अशेषेण दैवतं हि भवान् मम च अयम् अनुप्राप्तः महान् अभ्युदयो द्विज तव आगमनजः कृष्णः धर्मश्च अनुत्तमः द्विज इति हृदयसुखं निशम्य वाक्यं श्रुतिसुखम् आत्मवता विनीतम् उक्तं प्रथितगुणयशाः गुणैः विशिष्टः परमऋषिः परमं जगामहर्षम् इति श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 18 सर्गः सीतारामाभ्यां नमः 19 सर्गः
तच्छ्रुत्वा राजसिंहस्य वाक्यम् अद्भुतं विस्तरं हृष्टरोमा महातेजा विश्वामित्रः अभ्यभाषत सदृशं राजशार्दूल तव एवं भुवि न अन्यतः महावंशप्रसूतस्य वसिष्ठव्यपदेशिनः यत्तु मे हृद्गतं वाक्यं तस्य कार्यस्य निश्चयं कुरुष्व राजशार्दूल भव सत्यप्रतिश्रवः अहं नियममातिष्ठे सिद्ध्यर्थं पुरुषर्षभ तस्य विघ्नकरौ द्वौ तु राक्षसौ कामरूपिणौ व्रते तु बहुशः चीर्णः समाप्त्यां राक्षसौ इमौ मारीचश्च सुबाहुश्च वीर्यवन्तौ सुशिक्षितौ तौ मांसरुधिर ओघेन वेदिं ताम् अभ्यवर्षताम् अवधूते तथा भूते तस्मिन् नियम निश्चये कृतश्रमः निरुत्साहः तस्माद् देशात् अपाक्रमे न च मे क्रोधम् उत्सृष्टं बुद्धिः भवति पार्थिव तथा अभूता हि सा चर्या न शापः तत्र मुच्यते स्वपुत्रं राजशार्दूल रामं सत्यपराक्रमं काकपक्षधरं धीरं ज्येष्ठं मे दातुमर्हसि शक्तः हि एष मया गुप्तः दिव्येन स्वेन तेजसा राक्षसा ये विकर्तारः तेषामपि विनाशने श्रेयश्च अस्मै प्रदास्यामि बहुरूपं च न संशयः त्रयाणामपि लोकानां येन ख्यातिं गमिष्यति न च तौ रामम् आसाद्य शक्तौ स्थातुं कथञ्चन न च तौ राघवात् अन्यः हन्तुम् उत्सहते पुमान् वीर्य उत्सिक्तौ हि तौ पापौ कालपाशवशं गतौ रामस्य राजशार्दूल न पर्याप्तौ महात्मनः न च पुत्रगतं स्नेहं कर्तुमर्हसि पार्थिव अहं ते प्रतिजानामि हतौ तौ विद्धि राक्षसौ अहं वेद्मि महात्मानं रामं सत्यपराक्रमं वसिष्ठोऽपि महातेजा ये च इमे तपसि स्थिताः यदि ते धर्मलाभं तु यशश्च परमं भुवि स्थिरम् इच्छसि राजेन्द्र रामं मे दातुमर्हसि यदि अभ्यनिज्ञां काकुस्तस्य ददते तव मन्त्रिणः वसिष्ठप्रमुखाः सर्वे ततो रामं विसर्जय अभिप्रेतम् असंसक्तम् आत्मजं दातुमर्हसि दशरात्रं हि यज्ञस्य रामं राजीवलोचनं न अत्येति कालः यज्ञस्य यथा अयं मम राघव तथा कुरुष्व भद्रं ते मा च शोके मनकृताः इत्येवमुक्त्वा धर्मात्मा धर्मार्थसहितं वचः विरराम महातेजा विश्वामित्रः महामतिः स तन्निशम्य राजेन्द्रः विश्वामित्रवचः शुभं शोकेन मगताविष्टः चचाल च मुमोहः लब्धसंज्ञः तदा उत्थाय विषीदत भयान्वितः इति हृदयमनोविदारणं मुनिवचनं तद अतीव शुश्रुवान् नरपतिः अभवन् महान् महात्मा व्यथितमनाः प्रचचाल च आसनात् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 19 सर्गः सीतारामाभ्यां नमः 20 सर्गः तच्छ्रुत्वा राजशार्दूलः विश्वामित्रस्य भाषितं मुहूर्तम् इव निस्सज्ञः संज्ञावान् इदमब्रवीत् ऊनषोडशवर्षो मे रामः राजीवलोचनः न युद्धयोग्यताम् अस्य पश्यामि सह राक्षसैः इयम् अक्षौहिणी सेना यस्य अहं पतिः ईश्वरः अनया सहितः गत्वा योद्धा अहं तैः निशाचरैः इमे शूराश्च विक्रान्ताः भृत्या मे अस्त्रविशारदाः योग्याः रक्षो गणैः योद्धुं न रामं नेतुम् अर्हसि अहमेव धनुष्पाणिः गोप्ता समरमूर्धनि यावत् प्राणान् धरिष्यामि तावत् योत्स्ये निशाचरैः निर्विघ्ना व्रतचर्या सा भविष्यति सुरक्षिता अहं तत्र गमिष्यामि न रामं नेतुम् अर्हसि बालो हि अकृतविद्यश्च न च वेति बलाबलं न च अस्त्रबलसंयुक्तः न च युद्धविशारदः न च असौ रक्षसां योग्यः कूटयुद्धात् हि राक्षसाः विप्रयुक्तः हि रामेण मुहूर्तम् अपि न उत्सहे जीवितुं मुनिशार्दूलं न रामं नेतुमर्हसि यदि वा राघवं ब्रह्मन् नेतुमिच्छसि सुव्रत चतुरङ्गसमायुक्तं मया सह च तं नय 6 वर्षसहस्राणि जातस्य मम कौशिक कृष्णेन उपादितश्च अयं न रामं नेतुमर्हसि
चतुर्णाम् आत्मजानां हि प्रीतिः परमिका मम ज्येष्ठे धर्मप्रदाने च न रामं नेतुमर्हसि किं वीर्या राक्षसाः ते न च कस्य पुत्राः च केच ते कथं प्रमाणाः केच एतान् रक्षन्ति मुनिपुङ्गव कथं च प्रतिकर्तव्यं तेषां रामेण रक्षसां मामकैः वा बलैः ब्रह्मन् मया वा कूटयोधिनां सर्वं मेषं स भगवन् कथं तेषां मया रणे स्थातव्यं दुष्टभावानां वीर्य उत्सिक्ता हि राक्षसाः तस्य तद्वचनं श्रुत्वा विश्वामित्रः अभ्यभाषत पौलस्त्यवंशप्रभवः रावणो नाम राक्षसः स ब्रह्मणा दत्तवरः त्रैलोक्यं बाधते वृषम् महाबलः वीर्यः राक्षसैः बहुभिः वृतः श्रूयते च महाराज रावणः राक्षसाधिपः साक्षात् वैश्रवणभ्राता पुत्रः विश्रवसः मुनेः यदा न खलु यज्ञस्य विघ्नकर्ता महाबलः तेन संचोदितौ तौ तु राक्षसौ च महाबलौ मारीचश्च सुबाहुश्च यज्ञविघ्नं करिष्यतः इत्युक्तः मुनिना तेन राजा उवाच मुनिं तदा न हि शक्तो अस्मि संग्रामे स्थातुं तस्य दुरात्मनः स त्वं प्रसादं धर्मज्ञः कुरुष्व मम पुत्रके मम चैव अल्पभाग्यस्य दैवतं हि भवान् गुरुः देवदानवगन्धर्वाः यक्षाः पतकपन्नगाः न शक्ता रावणं सोढुं किं पुनः मानवायुधि स तु वीर्यवतां वीर्यम् आदत्ते युधि रावणः तेन च अहं न शक्तो अस्मि संयोद्धुं तस्य वा बलैः स बलः वा मुनिश्रेष्ठः सहितो वा मम आत्मजैः कथमपि अमरप्रख्यं सङ्ग्रामाणाम् अकोविदं बालं मे तनयं ब्रह्मन् नैव दास्यामि पुत्रकम् अत काल उपमौ युद्धे सुतौ सुन्द उपसुन्दयोः यज्ञविघ्नकरौ तौ ते नैव दास्यामि पुत्रकं मारीचश्च सुबाहुश्च वीर्यवन्तौ सुशिक्षितौ तयोः अन्यतरं योद्धुं यास्यामि स सुहृद्गणः अन्यथा तु अनुनेष्यामि भवन्तं सह बान्धवः इति नरपतिजल्पनात् द्विजेन्द्रं कुशिकसुतं सुमहान् विवेशमन्युः सुहृदैव मखे अग्निः आज्यसिक्तः समभवत् उज्ज्वलितः महर्षिवह्निः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे 20 सर्गः। सीतारामाभ्यां नमः।